सञ्जय उवाच। एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तपः न योत्स इति गोविन्दम् उक्त्वा तूष्णीं बभूवः। एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तपः न योत्स इति गोविन्दम् उक्त्वा तूष्णीं बभूवः। सञ्जय उवाच। एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तपः न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः। सञ्जय उवाच। एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तपः न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः। सञ्जय उवाच। एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तपः न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः। सञ्जय उवाच। एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तपः न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः। सञ्जय उवाच। एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तपः न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः।